सुवर्णरजतस्रजम् चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वाङ्गरथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्ती श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वं वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्व तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्य अलक्ष्मीः उपैतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारान्दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो आवह आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो आवह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् भगवते महालक्ष्मे सर्वसम्पदा प्रदायिने स्वाहा। ॐ नमो भगवते महालक्ष्मे सर्वसम्पदा प्रदायिने स्वाहा। या देवी सर्वभूतानां महालक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सर्वजनमङ्गलकारी सुखसम्पदादायिनी धनधान्यसम्पन्ना दुरितनाशिनी च सर्वत्र पूज्यते देवी सर्वसिद्धिप्रदायिनी सदा वसतु मम हृदि महालक्ष्मी महेश्वरी। ॐ ह्रीं श्रीलक्ष्मीभ्यो नमः। ॐ महालक्ष्म्यै नमः। श्रीमहालक्ष्मी
अष्टकम् नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भक्तमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्माता महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तुते। फलश्रुति महालक्ष्म्यष्टकम् स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राजम् प्राप्नोति सर्वदा। ॐ नमो भगवत्यै वासुदेवाय। स्तोत्रम् अङ्गं हरिचन्द्राङ्कं कमलनयनं कमलधरम् शिरोमणिनिभं चण्डीं करत्वयं मणिमालां पद्मासनस्थां पद्मासने पद्मिनीं सर्वसिद्धिप्रदां देवीं कनकधारां नमाम्यहम्। सौम्यामुदितामूर्तिं सर्वसम्पदा प्रदायिनीं सर्वदुःखहरं देवीं कनकधारां नमाम्यहम्। सर्वभूतहिते रतां सर्वत्र पूजितां भगवतीं सर्वसिद्धिदायिनी देवीं कनकधारां नमाम्यहम्। भगवते वासुदेवाय नमः। ॐ नमो भगवते वासुदेवाय नमः। ॐ विश्वं विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषसाक्षी क्षेत्रज्ञो अक्षररेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः
नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुभूतादिनिधि अव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भु आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतियात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वादि अच्युतः वृषाकपि अमेयात्मा सर्वयोगविनिःसृतः वसुवसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुविश्वयोनिः शुचिस्रवः अमृतः शाश्वतः स्थाणो वरारोहो महातपाः सर्वगः सर्वविद् भानुविश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कैः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्वष्ट्र चतुर्भुजः ब्राजिष्णुभोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघर्षुचियोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधनो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाद्रिधुक महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचि दमनो हस सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः अमृत्युः सरदृक्सिंह सनधाता सन्धिमान् स्थिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिः गुरु गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पति उदारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपातः आवर्तनो निवृत्तात्मा संवृतः समोपमडतरः कः संवृत्तकूवः मे मणिरुङ्खर्वेधरः सुप्रसानः प्रसन्नात्मा विश्वधुक् विश्वखु विकुः सत्कर्ता सम्भुगः साधु च हरुनारो यनोमरः असंख्येयो अपनीयात्मा विशिष्टः शिष्टपृत् शुचिः सिद्धार्थः सिद्धसङ्गतः सिद्धिदः सिद्धसमादनः अग्रशाही वृषभो विष्णु विषपर्वाग्रचोदरः वरफनो वरधवागश्च ऋरिक्के श्रुतिसमादनः शम्भजो दुर्धरो वाग्मी नहेन्द्रो वसुहो वसु मैं करूं तो गृहवरोपः शिखिविष्पि मकाश
दर्शनः ओजते जौहुतिधरः प्रकाशात् पदाम्बरः ऋद्धिस्पष्काशरो मगचन्दनं शुभवस्कर्तुकि ॐ गतां शाठरो भानुः शिशलिन्दो सुरईश्वरः ओषिधं च तपः शीघ्रः सत्यधर्मपराक्रमः भूतभव्यभवन्नाज प्रवरः पापरो वरवः कामः कामतुटकारुतः कामनामप्रदः यतः नुगादिभूत युगाहर्तो नूत्रमायो महाशरः स्कन्दधरो धूर्यो वरदो वार्यवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशुभतार शूर शौरि जनेश्वर अनुकूल शतावर पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरवृत महर्धिरुद्धो वृद्धात्मा महाक्षो गरुरुध्वजः अतुलः शरभो भीमः समयज्ञो हविधरेः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षरोहितो मार्गो हेतु दामोदर सहः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः पररद्विपरमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठधर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विणस्थविष्ठो अभूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोष सुखदः सुहितः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सौषो व्यापी नैकात्मानैककर्मकुतः वत्सरो वत्सलो वत्सीरत्नगर्भो धनेश्वर धर्मगुब धर्मकृद धर्मी सदसक्षरम् अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेहो महादेवो देवेशो देवद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञा अनम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरुजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भूनिधिरनन्तात्मा महोदधिशयो अन्तकः अजो महारः स्वाभाग्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाश्रृङ्गः कृतान्तकृत महावराहो गो
गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोचितः कृष्णो दृढः संकर्षणो अच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणं प्रदः विदिष्पृप्सरदगदया सोहो दाचिस्पतो दयो निज त्रिसामा सामगः शामगिर्वारिनिघीषचन्नकक्षतः सन्नाशकी शोभशापो निष्ठा शापिहेत्परायरः सुगन्धः शान्तिदः सृष्टात्मुदा भुवदेशजः गोहितो गोपटरगोतो वशधाक्षो विशक्तिरः तनिवरदेनि परुत्ता आसौंची पक्षिमकुच्छिरः श्रीवत्सवक्षमशिवासः श्रीविदिशीमताम्बरः श्रीवच्छेषच्छीनिवासं श्वेतविक्षीणथादरः श्रीवनः श्रीखरः श्रीयः श्रीहानो कक्कयशयः श्वाश्वस्वन्दः शतानन्दो नं देवज्योतिर्वरेश्वरः वजिधर्मविधेयात्मा सत्कीर्तश्चम्मसंशलः अतएव सर्वकः चक्षुरनिचक्षाशतस्थिरः भूषियो भूषणो भूतर्विशापक्षोकनाशनः ऐक्षिष्माणाच्युतः कङ्को विषौहाग्नो विषाकरम् ऐरक्षो कुबीरकः तन्नोमिदविक्रमः पालनेमि विहावीरः शौरशूरजनेश्वरः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो अर्हः प्रियकृतप्रीतिवर्धनः विहाय स गतिर्ज्योति सुरुचिर्हुतभुग्विभुः रविर्विरोचन सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मर्षिलोकधिष्ठानमद्भुतः सनातनतम कपिलः कपिरवर्यः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डलिचक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणकशमिणावरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवन पर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्युभयापः चतुरश्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः
यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभूत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञानतकृतयज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टाक्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति